बाल्यादेव दृढ़ीकुर्यात् सेवा विनम्रतादिकं निर्बलतां भयं चापि नैव गच्छेत् कदाचन। बाल्यादेव हि सत्संगं कुर्याद् भक्तिं च प्रार्थनां कार्या प्रतिदिनं पूजा पित्रोः पञ्चाङ्गवन्दना। विशेषसंयमः पाल्यः कौमार्ये यौवने तथा अयोग्यस्पर्शदृश्याद्यास्त्याज्यः शक्तिविनाशकाः। सत्फलोन्नायकं कुर्याद् उचितमेव साहसं न कुर्यात् केवलं यद्धि स्वमनोलोकरञ्जकम्। नियतोद्यमकर्तव्ये नालस्यम् आप्नुयात् क्वचित् श्रद्धां प्रीतिं हरौ कुर्यात् पूजां सत्सङ्गमन्वहम्। संगोत्र बलवान् लोके यथा संगम हि जीवनम् सतां संगम अतः कुर्यात् कुसंगम सर्वथा त्यजेत्। कामासक्तो भवेद्यो हि कृतघ्नो लोकवञ्चकः पाखंडी कपटी यश्च तस्य संगम परित्यजेत्। हरेस्तदवताराणां खंडनं विदधाति यः उपास्तेः खंडनं यश्च कुरुते परमात्मनः। साकृतिकं परब्रह्म मनुते यो निराकृति तस्य संगो न कर्तव्यस्तादृग्रन्थान् पठेन्नहि। खंडनं मन्दिराणां यो मूर्तीनां कुरुते हरेः सत्याहिंसादिधर्माणां तस्य संगं परित्यजेत्। गुर्वाश्रय विरोधी यो वैदिकशास्त्रखण्डकः भक्तिमार्ग विरोधी स्यात् तस्य संगं न चाचरेत्। बुद्धिमान् अपि लोके स्याद् व्यावहारिककर्मसु न सेव्यो भक्तिहीनश्चेत् शास्त्रपारङ्गतोऽपि वा। श्रद्धामेव तिरस्कृत्य याद्यात्मिकेषु केवलं पुरस्करोति यस्तर्कं तत्सङ्गमाचरेन्नहि। सत्सङ्गेऽपि कुसङ्गो यो ज्ञेयः सोऽपि मुमुक्षुभिः तत्सङ्गश्च न कर्तव्यो हरिभक्तैः कदाचन। हरौ गुरौ च प्रत्यक्षे मनुष्यभावदर्शनः शिथिलो नियमेयश्च न तस्य सङ्गमाचरेत्। भक्तेषु दोषदृष्टिः स्याद् अवगुणैकभाषकः मनस्वीयो गुरुद्रोही न च तत्सङ्गमाचरेत्। सत्कार्यनिन्दको यश्च सच्छास्त्रनिन्दको जनः सत्सङ्गनिन्दको यश्च तत्सङ्गमाचरेन्नहि। वचनानां श्रुतेर्यस्य निष्ठाया भञ्जनं भवेत्। गुरौ हरौ च सत्सङ्गे तस्य सङ्गं परित्यजेत्। भवेद्यो दृढनिष्ठावान् अक्षरपुरुषोत्तमे दृढभक्तिर्विवेकी च कुर्यात् तत्सङ्गमादरात्। हरिर्गुरोश्च वाक्येषु शङ्का यस्य न विद्यते विश्वासुर्बुद्धिमान् यश्च कुर्यात् तत्सङ्गमादरात्।